श्रीगुरुभ्यो नमः श्रीवेदव्यास अष्टोत्तरशतनामावली ॐ वेदव्यासाय नमः ॐ विष्णुरूपाय नमः ॐ पारासर्याय नमः ॐ तपोनिधये नमः ॐ सत्यसन्ताय नमः ॐ प्रशान्तात्मने नमः ॐ वाङ्मिने नमः ॐ सत्यवतीसुताय नमः ॐ कृष्णद्वैपायनाय नमः ॐ दान्ताय नमः ॐ बादरायणसंज्ञिताय नमः ॐ ब्रह्मसूत्रग्रदितवते नमः ॐ भगवते नमः ॐ ज्ञानभास्कराय नमः ॐ सर्ववेदान्ततत्त्वज्ञाय नमः ॐ सर्वज्ञाय नमः ॐ वेदमूर्तिमते नमः ॐ वेदशाखाव्यसनकृते नमः ॐ कृतकृत्याय नमः ॐ महामुनये नमः ॐ महाबुद्धये नमः ॐ महासिद्धये नमः ॐ महाशक्तये नमः ॐ महाद्युतये नमः ॐ महाकर्मणे नमः ॐ महाधर्मणे नमः ॐ महाभारतकल्पकाय नमः ॐ महापुराणकृते नमः ॐ ज्ञानिने नमः ॐ ज्ञानविज्ञानभाजनाय नमः ॐ चिरञ्जीविने नमः ॐ चिदाकाराय नमः ॐ चित्तदोषविनाशकाय नमः ॐ वासिष्ठाय नमः ॐ शक्तिपौत्राय नमः ॐ सुखदेवगुरवे नमः ॐ गुरवे नमः ॐ आषाढपूर्णिमा आषाढपूर्णिमापूज्याय नमः ॐ पूर्णचन्द्रनिभाननाय नमः ॐ विश्वनाथस्तुतिकराय नमः ॐ विश्ववन्द्याय नमः ॐ जगद्गुरवे नमः ॐ जितेन्द्रियाय नमः ॐ जितक्रोधाय नमः ॐ वैराग्यनिरताय नमः ॐ सुचये नमः ॐ जैमिन्यादिसदाचार्याय नमः ॐ सदाचारसदास्थिताय नमः ॐ स्थितप्रज्ञाय नमः ॐ स्थिरमतये नमः ॐ समाधिसंस्थिताशयाय नमः ॐ प्रशान्तिदाय नमः ॐ प्रसन्नात्मने नमः ॐ शङ्करार्यप्रसादकृते नमः ॐ नारायणात्मकाय नमः ओ स्व्यां सर्वोकहितरताय नम ओं अचतुदन ब्रह्मणे नम ओं द्विभुजापरकेशवाय नम ओं अफालोचनशिवाय नम ओं पर्रह्मस्वकाय नम ओं ब्रह्मण्याय नम ओं ब्राह्मणा नम ओं ब्रह्मणे नम ॐ ्रह्मविद्याविशारदाय नमः ॐ ब्रह्मात्मैकत्वविज्ञात्रे नमः ॐ ब्रह्मभूताय नमः ॐ सुखात्मकाय नमः ॐ वेदाब्जभास्कराय नमः ॐ विदुषे नमः ॐ वेदवेदान्तपारगाय नमः ॐ अपान्तरतमोनाम्ने नमः ॐ वेदाचार्याय नमः ॐ विचारवते नमः ॐ अज्ञानसुप्तिबुद्धात्मने नमः ॐ प्रसुप्तानां प्रबोधकाय नमः ॐ अप्रमत्ताय नमः ॐ अप्रमेयात्मने नमः ॐ मौनिने नमः ॐ ब्रह्मपदेरताय नमः ॐ पूतात्मने नमः ॐ सर्वभूतात्मने नमः ॐ भूतिमते नमः ॐ भूमिपावनाय नमः ॐ भूतभव्यभवज्ञात्रे नमः ॐ भूमसंस्थितमानसाय नमः ॐ उत्फुल्लपुण्डरीकाक्षाय नमः ॐ पुण्डरीकाक्षविग्रहाय नमः ॐ नवग्रहस्तुतिकारकाय नमः ॐ परिग्रहविवर्जिताय नमः ॐ एकान्तवाससुप्रीताय नमः निलयाय नमः ॐ मुनये नमः ॐ एकदन्तस्वरूपेण लिपिकारिणे नमः ॐ बृहस्पतये नमः ॐ भस्मरेखाविलिप्ताङ्गाय नमः ॐ रुद्राक्षवलिभूषिताय नमः ॐ ज्ञानमुद्रालसत्पाणये नमः ॐ स्मितवक्त्राय नमः ॐ जटाधराय नमः ॐ गभीरात्मने नमः ॐ सुधीरात्मने नमः ॐ स्वात्मारामाय नमः ॐ रमापतये नमः ॐ महात्मने नमः ॐ करुणासिन्धवे नमः ॐ अनिर्देश्याय नमः ॐ स्वराजिताय नमः इति श्रीवेदव्यास अष्टोत्तरशतनामावली संपूर्णम्